योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। जगद्गुरवे नमः। जगदम्बायै नमः। विश्वेस्मिन् अयं भारतदेशः आध्यात्मिकः दार्शनिकश्च। अत्रत्या जनाः अपि वेदविहित धर्मानुष्ठानेन धन्याः कृतकृत्याः। तस्मादेव प्रपञ्चदेशेषु एते दार्शनिका इति व्यवह्रियन्ते। वैदिकधर्माचरणेन अत्रत्या जनाः सर्वेपि धन्याः आसन्। वेदविहित कर्माचरणेन स्वजन्म धन्यम् अकुर्वन्। अयं भारतदेशः प्रपञ्चदेशेषु अत्युत्तमः पाश्चात्यापि भरतजातिमुद्दिश्य वदन्ति भरतजातिः तत्त्वविदां खनिः इति। वस्तुतः प्रपञ्चदेशेषु न केवलं भारतदेशस्य, अत्र ये धर्मम् आचरन्ति, यज्ञयागादीन् कारयन्ति, कुर्वन्ति च, ते सर्वेपि सर्वदा प्रपञ्चदेशेषु उत्तमाः धन्याः दार्शनिकाः इति सर्वे वदन्ति। ईदृशदेशे प्राचीनकालतः नैके सम्प्रदायाः प्रवर्तिताः। इदानीम् अहम् अस्यां ज्ञानधारायां दर्शनेषु अद्वितीयम् अद्वैतदर्शनम् इत्यंशमधिकृत्य वक्तुमिच्छामि। वस्तुतः विचार्यमाणे अयमंशः केवल मौखिक उपन्यासेन ज्ञातो भवति।
अस्य विषयस्य परिपूर्णतया अवगन्तुं वाक्यार्थो वा शास्त्रार्थो वा कर्तव्यः। परन्तु अत्र केवलम् अद्वैत दर्शने आदरेण अहम् इतरेभ्यः दर्शनेभ्यः अद्वैतदर्शनस्य विशिष्टतां वक्तुमेव इमम् अंशं स्वीकृत्य इदानीं वक्तुं प्रभवामि। दर्शनेषु अद्वितीयम् अद्वैतदर्शनम् इत्यस्य विवरणे नैके विषयाः वक्तव्याः। तेषु प्रथमतया धर्मार्थकाममोक्ष रूपचतुर्विध पुरुषार्थ अपि वक्तव्याः। तत्र धर्म अर्थ काम मोक्षेषु परमः पुरुषार्थः मोक्ष एव। धर्मो वा धर्म अनुविद्ध अर्थ कामो वा यदि मोक्ष साधनीभूत ज्ञान साधने साधनानि भवन्ति तर्हि तेषां धर्मार्थकामानां पुरुषार्थता। नो चेत् केवलं धर्मार्थकामाः शाब्दिका एव भवन्ति, न पुरुषार्थाः। वस्तुतः पुरुषार्थस्तु परमपुरुषार्थः मोक्ष एव। अतः तादृश परमपुरुषार्थरूप मोक्ष एव अद्वैतदर्शनम्। नाम अद्वैतदर्शनजनितज्ञानेन सुसम्पन्नो मोक्षः इत्यर्थः। अत्र प्रथमं धर्मार्थकाममोक्षरूपचतुर्विध पुरुषार्थ विज्ञाने सति तदनन्तरं तत्र परमपुरुषार्थः मोक्ष इति ज्ञाने सति तदनन्तरं तादृशमोक्ष जनने मोक्ष उत्पत्तौ अथवा मोक्षसिद्धौ ज्ञानस्यैव कारणत्वं। ज्ञानं तु दर्शनरूपम् इति दर्शनविषयेपि वक्तव्यम्। अर्थात् दर्शनशब्दस्य विचारोऽपि अत्र कर्तव्यः। दृशिर्प्रेक्षणे इत्यस्मात् धातोः युट्प्रत्यये कृते दर्शनशब्दः निष्पन्नो भवति। तत्र चाक्षुषं यदि दृशिर्प्रेक्षणे इति धातोः लुट्प्रत्यये कृते उत्पन्नस्य दर्शनशब्दस्य अर्थः चाक्षुषं ज्ञानं भवति। एतादृश चाक्षुषजन्य प्रत्यक्षपदार्थेषु दर्शनशब्दः शब्दस्य अर्थो एते भवन्ति, अर्थाः एते भवन्ति। चाक्षुषजन्यप्रत्यक्ष
पदार्थेषु दर्शनशब्दस्य वृत्तिः भवति। इदं विद्वद्भिः नाङ्गीक्रियते। कुत चेत् दर्शनशब्दस्य केवलं पदार्थेषु चाक्षुषज्ञानप्रत्यक्षपदार्थेषु यदि वृत्तिः स्यात् तत्र किं प्रयोजनं? विदुषां तु मतं वाङ्मयापरपर्यायेषु दर्शनशब्दवृत्तिः तैः अभिलषिता। अर्थात् शब्दरूप शास्त्रे दर्शनशब्दस्य वृत्तिः अंगीकार्या, न तु चाक्षुषजन्यप्रत्यक्षपदार्थेषु। अत्रापि यदि वाङ्मयापरपर्याये शास्त्रे अथवा शब्दे इति उच्यते चेत् सर्वेषु शास्त्रेषु दर्शनशब्दस्य वृत्तिर्भवति वा इति चेत् न। यत्र दर्शनशास्त्रं षोडा भिद्यते इत्यपि षट्त्वमुक्तं, तत्रैव दर्शनशब्दस्य वृत्तिः भवति। दर्शनशब्दार्थः तानि दर्शनान्येव भवन्ति, न तु सर्वशास्त्रेषु दर्शनवृत्तिः इति। एतावता अत्र किं ज्ञायते इति चेत् दर्शनं नाम दृश्यते। दर्शनशब्दस्य ज्ञान सामान्यार्थत्वेपि दृश्यते, साक्षात् क्रियते अनया इति दर्शनम्। अर्थात् दृश्यते साक्षात् क्रियते आत्मा इति। अनया दर्शनशब्दस्य तत्र विद्वद्भिः अंगीकृत षोडविभक्त दर्शनेष्वेव वृत्तिः भवति इति सर्वेषामपि अभिप्रायः। तेन इदानीं किमासीत् चेत् दर्शनशब्दः षड्दर्शनेषु प्रवृत्तः नेतरेषु अथवा चाक्षुषजन्य प्रत्यक्ष पदार्थेषु। अतः इदानीम् एतानि षड्दर्शनानि ज्ञात्वा षड्दर्शनेषु ये सिद्धान्ताः प्रतिपादिताः तानपि ज्ञात्वा तेभ्यः दर्शनेभ्यः कथम् अद्वैतदर्शनम् अद्वितीयम् अर्थात् असामान्यं विशिष्टञ्च भवति इति अस्माभिः वक्तव्यम्। अत्र तावत् केचन नास्तिकदर्शनान्यपि उक्तवन्तः, परन्तु तेषां प्रत्यक्ष प्रमाण अधीनतया न विद्वज्जनामोदं केवल पामरसम्मतिं च लब्ध्वा ते तानि दर्शनानि केवलम् आचार्य जीवनकालपर्यन्तमेव तेषां स्थितिः, अनन्तरं तु तादृश नास्तिकदर्शनानि सर्वाण्यपि गतान्येव। तस्मात् तादृश नास्तिकदर्शनविषये नास्ति इति हेतोः चर्चां न करोमि। इदानीं यानि आस्तिकदर्शनानि सन्ति तानि विचारयामः।
प्रथमं तावत् सांख्यदर्शनम्। इदं सांख्यदर्शनं कपिलमुनिना प्रवर्तितं। तस्मात् कापिलदर्शनमित्यपि अस्य दर्शनस्य नाम। अत्र एतैः मूलप्रकृतिरविकृतिः महदाद्याः प्रकृतिविकृतयः सप्त षोडशकश्च विकारो न प्रकृतिर्न विकृतिः पुरुषः इति 25 तत्त्वानि प्रतिपादितानि। येषाम् अभिप्राये प्रकृतिरेव कर्त्री। पुरुषः पुष्करपलाशवन् निर्लिप्तः। पुरुषस्य कर्तृत्वं नास्ति। येषां सिद्धान्ते पुरुषस्य कर्तृत्वमेव नास्ति, प्रकृतिरेव कर्त्री। प्रकृतिसम्बन्धवशात् अयं पुरुषः कर्तृत्वाभावेपि चेतनोऽहं करोमि इत्यादि गच्छामि वदामि इति सर्वमपि वदति। वस्तुतः अस्य पुरुषस्य कर्तृत्वमेव नास्ति अस्मिन् सिद्धान्ते, केवलं प्रकृत्या एव कर्तृत्वं। परन्तु प्रकृत्या यः सम्बन्धः अस्ति पुरुषस्य, तेन पुरुषो वदति अहं गच्छामि, अहं वदामि इत्यादयः। परन्तु पुरुषस्य तादृशी क्रिया, तादृशं कर्तृत्वम् एव नास्ति। अत्र एते वदन्ति प्रकृत्या सह पुरुषस्य अवास्तविकः यः सम्बन्धः अस्ति, अर्थात् प्रकृतिः कर्तृत्वेन भिन्ना, पुरुषः निर्लिप्ततया भिन्नः। अनयोः सम्बन्धः अवास्तविकः। यदि प्रकृत्या सह पुरुषस्य सम्बन्धः अस्ति, सः अवास्तविकः सम्बन्धः एव संसारः। येषां मते स एव तदेव अज्ञानं, स एव संसारः। यदि स्यात् प्रकृतिपुरुषयोः विवेकज्ञानम्, अर्थात् प्रकृतिर्भिन्ना पुरुषस्तु भिन्नः, प्रकृतिपुरुषयोः कोऽपि सम्बन्धो नास्ति, यः सम्बन्धः विद्यते स सम्बन्धः अवास्तविकः इति येषाम् इति विवेकज्ञानं जायते चेत् स एव मोक्षः इति येषां मतम्। तस्मात् प्रकृतिपुरुषयोः अवास्तविकः सम्बन्धः यदस्ति, संबंध विवेके प्रकृतिपुरुषयोः संबंध विवेके, अर्थात प्रकृतिपुरुषयोः विवेकज्ञानं पुरुषः प्रकृत्यपेक्षया भिन्न एवेति यदि बुद्धि स्यात् स एव मोक्ष इति सांख्य दर्शनकाराणाम् अभिमतम्। अनन्तरं योगदर्शनम्, इदं द्वितीयम् आस्तिकदर्शनम्। अस्य प्रवर्तकः पतञ्जलिः। ये सांख्याचार्यैः यदुक्तं तदेव अनुसरन्ति, परन्तु तत्र परमेश्वरं यदुक्तं सांख्यैः 25 तत्त्वानि सांख्यैरुक्तं अधिकतया एभिः पतंजलि महर्षिभिः परमेश्वरं 26 तत्त्वरूपेण अधिकतया प्रतिपाद्यते। तस्मात् अन्यविषयेषु सांख्यमतमेव एते अनुसरन्ति, परन्तु ते निरीश्वरवादाः सांख्याः। एते
पञ्चविंशतितत्त्वैः सह तत्त्व पञ्चविंशतितत्त्वात् अधिकं परमेश्वरमपि षड्विंशतितत्त्वरूपेण एते अङ्गीकुर्वन्ति। तस्मादेव माधवाचार्येणापि उक्तं शेश्वरसाङ्ख्यमिति नाम्ना उल्लिखितम्। इदं योगदर्शनमित्यस्ति, परन्तु साङ्ख्यमित्यपि अस्य नामान्तरं माधवाचार्येण उक्तम्। साङ्ख्याः ईश्वरसिद्धेः ईश्वर असिद्धेः तेषां पञ्चविंशतितत्त्वानि, येषां तु षड्विंशतितत्त्वानि इति अनयोर्भेदः। येषां मते मोक्षः कः इत्येत् ईश्वररूपां समाधिम् उद्दिश्य साधनत्वेन अष्टौ यमनियमासनप्राणायामप्रत्याहारधारणाध्यानसमाध्यष्टाङ्गमुलु अष्टाङ्गानि यानि सन्ति, यानि विहितानि, ईदृशैः अष्टाङ्गैः समाधौ सिद्धौ सत्यां प्रकृतिपुरुषयोः भेदः सिद्ध्यति। तत्पूर्वम् अष्टाङ्गैः समाधौ सिद्धौ सत्यां प्रकृतिपुरुषयोर्भेदः सिद्ध्यति। यदा प्रकृतिपुरुषयोर्भेदः सिद्ध्यति तदनन्तरं पुरुषस्य असङ्गतया दुःख अत्यन्ताभावरूपमोक्षः सिद्ध्यति। अर्थात् अत्र सांख्यदर्शने यथा अस्ति प्रकृतिपुरुषयोः भेदः, अवास्तविकः सम्बन्धः, तत्र अवास्तविकसम्बन्धः यदि विवेकेन जानीमः, प्रकृतिः अन्या पुरुषस्तु अन्यः इति भेदः वयं जानीमः, स एव मोक्ष इति तत्र उक्तम्। अत्र अष्टाङ्गैः समाधौ सिद्धौ सत्यां यद् ज्ञानं जायते, प्रकृतिर्भिन्ना पुरुषस्तु अन्यः इति, स विवेकः दुःख अत्यन्ताभावरूपः मोक्षः इति वैशेषिकाणां मतम्। क्षम्यताम्, इदं पतञ्जलि योग शेश्वरसाङ्ख्यवादिनां मतम्। अनन्तरं न्यायदर्शनम्, इदं तृतीयम् आस्तिकदर्शनम्। अत्र इदं दर्शनं गौतममुनिना प्रवर्तितम्। अस्मिन् न्यायदर्शने सर्वमपि जगत् दुःखमेव, किञ्चित् सुख सत्त्वेपि तदपि दुःखपर्यवसायी इति तेषाम् आशयः। अत्र न्यायदर्शने तेषाम् अभिमतं किमिति चेत् सर्वमेतत् जगत् दुःखमेव, अस्माभिः तदा तदा अनुभूयते। तत्र तत्र यदि सुखम् अनुभवामः तत्सुखमपि दुःखमेवेति एते वदन्ति। तत्सुखस्य अनित्यत्वात् वयम् एकदा कमपि लब्ध्वा आनन्दं प्राप्य तदनन्तरं तद् नष्टे दुःखमपि प्राप्नुवामः। तस्मात् यद् दुःखं यत् सुखमिव दृश्यते तदपि दुःखमिति येषां मतं। तस्मात् नैयायिकानां मते सर्वं जगत् दुःखमेव, सुखमिति यद् अस्माभिः दृष्टं तदपि दुःखरूपमेवेति तेषां मतम्।
अत्र तादृशदुःखनिवृत्तिरेव मोक्ष इति येषां मतं। तादृशदुःखनिवृत्तिः कथं भवति इति चेत् येषां मते षोडशपदार्थतत्त्वज्ञानेन एतादृशदुःखनिवृत्तिर्भवति इति येषां मतं। येषां मते प्रमाणप्रमेय संशय प्रयोजन दृष्टांत सिद्धांत अवयव तर्क निर्णय जल्प वितंड हेत्वाभास छल जाति निग्रहस्थानानाम् इति षोडश पदार्थाः येषां मते सन्ति। येषां पदार्थानां तत्त्वज्ञानेन मोक्षः सिद्ध्यति इति नैयायिकानां सिद्धान्तः। सांख्यदर्शने प्रकृतिपुरुषयोः विवेकः, पतंजलदर्शने योगदर्शने तु अष्टांगैः समाधौ सिद्धौ सत्यां प्रकृतिः भिन्ना पुरुषस्तु भिन्नः अन्यः इति यद् ज्ञानमस्ति तन्मोक्ष इति योगदर्शने। नैयायिकदर्शने तु षोडशपद सर्वं जगत् दुःखं रूपमेव, तत्र षोडशपदार्थानां तत्त्वज्ञाने सति मोक्षो जायते, तत्त्वज्ञानमेव मोक्ष इति येषां मतम्। अनन्तरं तावत् वैशेषिकदर्शनम्। इदमपि दर्शनं न्यायदर्शनेन एकवाक्यताम् आपद्यते। एतेपि नैयायिका एव। कणादः अस्य प्रवर्तकः, वैशेषिकदर्शनप्रवर्तकः कणादमहर्षिः। सः अणुवादी, परमाणुवादी। परमाणूनां भेदनार्थम् अयं कणादः विशेषपदार्थः अंगीकृतः, विशेषपदार्थः अन्यः अंगीकृतः, अयम् अनेन अंगीकृतः। कणादमहर्षिणा परमाणूनां भेदसिद्ध्यर्थं विशेषपदार्थः अंगीकृतः। स विशेषपदार्थ अंगीकरणेन अस्य सिद्धान्तस्य वैशेषिकदर्शनमिति नाम अभवत्। वस्तुतः न्यायदर्शनस्य यथातथं न्यायदर्शनमेव एतेपि अनुसरन्ति, परन्तु तत्र परमाणुभेदनार्थं यो विशेषपदार्थः अनेन अंगीकृतः, तस्मात् इदं दर्शनं वैशेषिकदर्शनमासीत्। अस्मिन् सिद्धान्ते ईश्वरोक्तत्वादेव वेदस्य प्रामाण्यम् अभ्युपगच्छन्ति। अन्ये तु शास्त्रविषयाः नैयायिकेन समाना इति। अत्र भेदस्तु एक एव। एते वेदस्य प्रामाण्यम् अङ्गीकुर्वन्ति, परन्तु वेदस्य ईश्वरोक्तत्वं पौरुषेयत्वम् एते वदन्ति। वस्तुतः वेदः अपौरुषेयः, परन्तु ये वैशेषिकाः वदन्ति वेद ईश्वरोक्तत्वात् वेदस्य प्रामाण्यम् एते वदन्ति। अयमेक एव भेदः वैशेषिकदर्शने। येषां मतेपि जगत् दुःखरूपमेव, पदार्थविज्ञाने सति अत्रापि तत्त्वज्ञाने सति स एव मोक्ष इति एतेपि वदन्ति। एवं रूपेण एतानि चत्वारि दर्शनानि स्वस्वमतानि तत्र उक्तवन्तः। आचार्यैः उक्तानि मतानि
तत्र पदानि उक्तानि। इदं तावत् इदं पञ्चमं पूर्वमीमांसादर्शनम्। इदम् अत्र किञ्चित् वक्तव्यम्। एतावत्पर्यन्तं यदुक्तं चतुर्षु दर्शनेषु तद् तेषां मते सत्यं भवतु नाम, परन्तु सार्वजनीनं तु तन्न भवतु। इदानीं यदुच्यते पूर्वमीमांसा दर्शनं तत्तु तत्र विचारणीयमेव। अद्वैतदर्शनं यदस्ति तत् सर्वोत्कृष्टम् अद्वितीयमेव, परन्तु पूर्वमीमांसादर्शनं यदस्ति इदमपि कर्मानुष्ठानरूप विषये तु प्रमाणमेव भवति। वेदः कर्म ज्ञानकाण्डद्वयात्मकत्वेन द्विविधः इति वदन्ति। तत्र कर्मकाण्डः ज्ञानकाण्डः इति वेदे द्वौ भागौ विद्येते। वेदस्य आरम्भभागः यदस्ति तत्सर्वमपि कर्मकाण्ड इति वदन्ति। उत्तरभागः अन्तः वेदस्य अन्तः तत् ज्ञानकाण्ड इति वदन्ति। अस्य दर्शनस्य प्रवर्तकः जैमिनिमहर्षिः। अथातो धर्मजिज्ञासा इति जैमिनिना कर्मकाण्ड विषये सिद्धान्तम् उक्तमासीत्। यज्ञयागादिक्रियारूपः धर्मः सविस्तरं अथातो धर्मजिज्ञासा इत्यारभ्य अयं जैमिनिमहर्षिः यज्ञयागादिक्रियारूपं धर्मम् उक्तवान्। सविस्तरं विचार्य प्रपञ्चितः। तत्र वेदविहितकर्मानुष्ठानं धर्मः इति तेषां मतम्। अस्माकमपि मतं तदेव। वयं सर्वेपि तदेव कुर्मः। वेदविहितधर्मानुष्ठानमेव कुर्मः। तत् व्यतिरेकः धर्मो नास्ति। अस्माभिः अवश्यम् अनुसरणीयः धर्मः। अत एव पूर्वमीमांसादर्शनम् अपि अस्माभिः आचरणीय एव। तस्मादेव यज्ञयाग वेदविहितकर्मानुष्ठानं धर्मः तद्विरुद्धस्तु अधर्मः इति तेषां मतम्। वयमपि तदेव वदामः इदानीं। ये सन्ति वेदविरुद्धाः ते धर्मविरुद्धाः इति। ये सन्ति वेदविहित अनुष्ठानं कुर्वन्ति ते धार्मिकाः इति। तस्मात् येषां मते वेदविहितकर्मानुष्ठानमेव धर्मः, तद्विरुद्धश्च अधर्मः। अयं धर्म एव मोक्षमार्ग इति एते वदन्ति। तत्तु अस्माभिः नाङ्गीकरणीयम्। एते वदन्ति धर्मः मोक्षमार्गे इति। धर्मः मोक्षमार्गे इति चेत् ज्ञानस्य आवश्यकता कुत्र नास्ति एव। ज्ञानादेव तु कैवल्यम्।
तत् मोक्षकारणं भवति। येषां मते वेदविहितकर्मानुष्ठानं समीचीनमेव, तद्विरुद्धम् तद्विरुद्धः अधर्मः इत्यपि समीचीनमेव, यदुक्तं जैमिनिना तत्सर्वमपि अस्माभिः अनुष्ठेयमेव, परन्तु यदुक्तं जैमिनिना धर्म एव मोक्षमार्गः, धर्मस्यैव मोक्षसाधनत्वं, अस्मिन् मते मोक्षस्तु सुखरूपः, स्वर्गादयः येषां मते स्वर्गादय एव मोक्षः इति एते वदन्ति। स तु नाङ्गीकार्यः, वयं नाङ्गीकुर्मः, एवमेव पुण्यजितो लोकः क्षीयते इति। पुण्यजितः लोकः पुण्यसमाप्तौ पुनः जननं भविष्यति इति तादृश स्वर्गरूपस्य मोक्षस्य अङ्गीकारः अस्माभिः नाङ्गीक्रियते। स्वर्गस्य मोक्षत्वं नाङ्गीक्रियते अस्माभिः। कुतः चेत् तस्य अनित्यत्वात्। तस्मादेव अन्यविषयेषु पूर्वमीमांसा दर्शनस्य साधुत्वेपि मोक्षकारणत्वे मोक्षसिद्धान्ते तु तत्र अनित्यत्वात् अस्माभिः तस्य केवलं ऐहिक धर्मानुष्ठानेन, इहलोके धर्मानुष्ठानेन लब्धस्वर्गः अनित्य इत्येव अस्माकम् अभिप्रायः। अत्र इतः न किमपि वक्तव्यम्। आचरणीय एव वेदविहितो धर्मः। यावत्पर्यन्तं जिज्ञासा न जायते तावत्पर्यन्तं कर्मानुष्ठाने एव वयं सर्वेपि स्थित्वा कर्मानुष्ठानं कर्तव्यमेव। परन्तु धर्मः न मोक्षमार्गः, धर्मसिद्धः स्वर्गः न मोक्षः इति अस्माकं सिद्धान्तः।